सर्व ऐश्वर्यप्रद लक्ष्मी कवचम्। श्रीमधुसूदनुवाच। गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद् धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुर सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच। गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद् धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुर सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद् धृत्वा जगतां श्रेष्ठः सर्वैश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालया सुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद् धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालया सुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद् धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालया सुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन। तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः। शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद् धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालया सुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच गृहान् कवचं शक्रा सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद् धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालया सुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन। तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः। शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच। गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद्धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालया सुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन। तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः। शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच। गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद्धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचनम्। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेतु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद् धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मीः कमला पातु लोचनम्। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीमधुसूदनुवाच गृहान् कवचं शक्र सर्वदुःखविनाशनं परमेश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद् धृत्वा जगतां श्रेष्ठः सर्व ऐश्वर्युतो विधिः। बभूवुर्मनवः सर्वे सर्वैश्वर्ययुतो यतः। सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिविधि पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालया सुर। सिद्धैश्वर्यजपेष्वेव विनियोगः प्रकीर्तितः। यद् धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसुर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीं पद्मालयायै स्वाहा वक्षः सदावतु। पातु श्रीमं कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्मै नमः पादौ पातु मे सन्ततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्मै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्मै स्वाहा मां पातु सर्वतः। अथ फलश्रुति इति ते कथितं वत्स सर्वसम्पत्करं परं सर्व ऐश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुभ्यचर्यविधिवत् कवचं सरेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जाहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचं ज्ञात्वा भजे लक्ष्मीं सुमन्दधिः। शतलक्षप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। इति श्री ब्रह्मवैवर्ते इन्द्रप्रति हरिणोपदिष्टं लक्ष्मीकवचं सम्पूर्णम्।